तृतीयरङ्गः ऊरुटम्बलं विद्यालयः अय्यङ्कालिः अनुचराः पञ्चमी च विद्यालयं प्रविशन्ति। नेपथ्यगीतम् आ इति यदि जानाति ज्वलति सदा हृदि तस्यापि विज्ञानाग्निकणः सततं स्वर्णमयूखसमानोऽपि। भूप्रभुः तस्य अनुचराश्च सक्रोधमागच्छन्ति। भूप्रभुः सगौरवं नैतावता कोऽपि तिरस्कृतोऽत्र आगतः एतैः साकं त्वमत्र। अय्यङ्कालिः प्रभो सर्वकाराणाम् आज्ञा विद्यते। भूप्रभुः सक्रोधं धिक्तामाज्ञां। नेपथ्ये शब्दकोलाहलः। भूप्रभोः अनुयायिनः अय्यङ्कालिनम् अनुचराञ्च बलेन निष्कासयन्ति। चतुर्थरङ्गः नेपथ्यगीतम् दिनानि बहूनि यान्ति सखे समस्तदुरितसमेतानि अवसर एषः सर्वेषां विज्ञानाक्षरमधुपातुम्। अध्यापकः छात्राश्च प्रविशन्ति। अध्यापकः सशोकं छात्रान् प्रति तान् हठात् बहिष्कृत्य। विनुः सकुतूहलं किमभवत्? अध्यापकः सदुःखम् अधिकारी रात्रौ विद्यालयं ज्वालयामास। रिया ससंशयं किमर्थं गुरो? अध्यापकः सगौरवं तिरस्कृतायाः पञ्चम्याः स्पर्शनेन विद्यालयः अशुद्धः इति धिया। छात्राः मिलित्वा हा हन्त। अध्यापकः तत्स्मरणार्थमेव दीर्घपीठिका अत्र स्थापिता। विनुः कालातीतो महानुभावः। अध्यापकः समन्दहासं निषिद्धावसराणां निरालम्बानां जनानां मध्यात् बिरुदधारिणमानयनमेव मे लक्ष्यमिति उद्घोषितवान् महानुभावः। तन्मया सः स्वप्नोऽपि पुष्पितः। छात्राः मिलित्वा अनन्यदृश्याः समरपद्धतीः आविष्कृत्य पतितजनानां समुद्धारणं साधितवानयम्। विनुः ससन्देहम् एतादृशाः बहवः धन्यात्मानः अपि आसन् किल? अध्यापकः निश्चयेन चट्टम्बिस्वामी श्रीनारायणगुरुदेवः अय्यावैकुण्ठस्वामी चावरयच्चन् मुहम्मद् अब्दुर्रहमान् साहिब् वक्कम् अब्दुल् खादर् मौलवी इत्येवमादयः। शाजिः ससन्तोषं प्रेक्षकान् वीक्ष्य अद्याध्ययने सर्वेषाम् अधिकारः। रिया साभिमानम् एतेषाम् आचार्याणां कठिनप्रयत्नेनैव अद्यतना कैरळी सुघटिता सुशोभिता सुविकसिता। अध्यापकः प्रेक्षकान् वीक्ष्य सर्वदा सर्वथा स्मराम तन्नाम अय्यङ्कालिः। नेपथ्ये अज्ञानान्धकारस्य विवेचनासमत्वयोः अस्पृश्यत्वादिसमस्यानां विरामोऽत्राभवत् तदा।